अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य गच्छेत् केरलम्। अत्रावधौ पलक्कड् नगरे असौ विशालजनसभाम् अपि सम्बोधयेत्। अथ मार्गप्रदर्शनपरं कार्यक्रमं प्रकृत्य प्रदर्शयेत् प्रधानमन्त्री स्वकीयां भाजपादलस्य शक्तिम्। असम राज्ये निर्वाचन प्रचाराभियानं तीव्रीभूतम्। भाजपा दलस्य प्रसिद्ध प्रसारकः अमित शाह अद्य सोनितपुर नलबाड़ी इति स्थानद्वये कुर्यात् जनसभाम्। कांग्रेस दलं समेत्य अन्यानि दलानि अपि प्रचाररणे सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतस्य माध्यमेन देश-विदेशवासिभिः समं निजविचारान् संविभाजयेत्। आकाशवाण्याः अथ दूरदर्शनस्य सर्वाभ्यः वाहिनीभ्यः प्रसारितः भवेत् कार्यक्रमः। रक्षामंत्री राजनाथ सिंह पश्चिमैशिया संघर्षकाले ऊर्जापूर्तौ संबन्धितप्रकरणे च समीक्षायै मन्त्रिसमूहोपवेशनस्य अध्यक्षतां विहितवान्। भारतीय नागरिकसुरक्षां प्रति प्रशासनस्य प्रतिबद्धता भृशं निवेदिता रक्षामन्त्रिणा। पश्चिमैशिया क्षेत्रे प्रवर्तमानः संघर्षः तीव्रीभूतः। संयुक्तराज्यामेरिकादेशीयाः आधुनिकयुद्धपोताः प्राप्ताः निर्धारितम् अभियानपरं क्षेत्रं। 25% सामुद्रिकसैनिकाः साक्षात् युद्धस्य सन्ति सज्जतायाम्। खेलो इंडिया ट्राइबल गेम्स इत्यस्यां प्रतियोगितायां कर्णाटकदलं 15 स्वर्णपदकानि विजित्य अस्ति शीर्षस्तरे। ओडिशादलं च 9 स्वर्णपदकानि लब्ध्वा प्रवर्तते द्वितीये स्थाने। अथ वार्ताः विशदय। अद्य प्रधानमन्त्री नरेन्द्र मोदी केरल राज्यं प्रति गच्छेत्। केरल राज्ये भारतीय जनता पार्टी इत्येतस्य दलस्य नैर्वाचनिकप्रचाराभियानम् इतोपि प्रबलं कर्तुं प्रधानमन्त्री पलक्कड् त्रिशूर् इत्यनयोः क्षेत्रयोः आयोज्यमानेषु भव्यकार्यक्रमेषु सम्मिलितः स्यात्। अत्रावधौ असौ पलक्कड् नगरे विशालजनसभामपि सम्बोधयेत्। अथ एकस्मिन् मार्गप्रदर्शनपरं कार्यक्रमं प्रकृत्य प्रधानमन्त्री भाजपादलस्य स्वाम् अद्भुतां शक्तिमपि प्रदर्शयेत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतस्य माध्यमेन देश-विदेशवासिभिः समं निजविचारान् संविभाजयेत्। मासिकस्य रेडियो इत्याख्यस्य कार्यक्रमस्य एतस्य संस्करणं 3200तमम् अस्ति। तावत् मन की बात इत्येषः कार्यक्रमः आकाशवाण्याः अथ दूरदर्शनस्य सर्वाभ्यः वाहिनीभ्यः प्रसारितः स्यात्। एतस्य च सजीवं प्रसारणं AIR न्यूज़, DD न्यूज़, प्रधानमन्त्रिणः कार्यालयस्य अथ सूचना प्रसारण मन्त्रालयस्य यूट्यूब वाहिनीभ्यः अपि प्रसारितः स्यात्। प्रधानमन्त्री नरेन्द्र मोदी नोएडा अन्ताराष्ट्रिय विमानपत्तनस्य प्रथमचरणस्य उद्घाटनं विहितवान्। विमानपत्तनस्य एतस्य प्रथमस्य चरणस्य 200-11 कोटि राशिः निवेशेन सज्जता विहिता वर्तते। यमुना एक्सप्रेसवे इति द्रुततरगामि राजमार्गे स्थितम् इदं पत्तनम् अत्याधुनिकसेवाभिः संयुतं मल्टी मॉडल इति केन्द्ररूपेण विकसितमस्ति, यद् राजमार्ग, रेल, मेट्रो, क्षेत्रीय परिवहन प्रणालिभिः सरलतया सम्बध्यते। एतद् विमानपत्तनं देहली राष्ट्रीय राजधानी क्षेत्रे द्वितीयस्य अन्ताराष्ट्रिय विमानपत्तनस्य रूपेण विकसितमस्ति। एतस्मै राजधानी क्षेत्रस्य उभे अपि पत्तने सम्मिल्य एकीकृत विमानन प्रणाली रूपेण कार्यं कुर्यातां, येन यात्रिक्षमता वर्धेत, सहैव सम्मर्दोऽपि न्यूनी भवेत्। प्रधानमन्त्री नरेन्द्र मोदी स्वसंबोधने उक्तवान् यत् अधुना उत्तरप्रदेशः अधिकतमान्ताराष्ट्रिय विमानपत्तनमत्सु राज्येषु सम्मिलितः अभवत्।
प्रधानमंत्री उक्तवान् यदि इयं परियोजना नवयुवकानां भविष्यं नवम् उड्डयनं दास्यति। तेन पश्चिमैशियावर्ति युद्धस्य उल्लेखं कुर्वता उक्तं यत् देशः संकटस्य आसां परिस्थितीनां पूर्णशक्त्या सामुख्यं करोति। पश्चिम एशिया में 1 महीने से युद्ध चल रहा है। युद्ध की वजह से कई सारे देशों में खाने पीने के सामान, पेट्रोल, डीजल, गैस, खाद, ऐसी कई जरूरी चीजों का चारों तरफ संकट पैदा हो गया है। भारत भी इस संकट का पूरी शक्ति से मुकाबला कर रहा है। सरकार हर वो कदम उठा रही है जिससे सामान्य परिवारों पर, हमारे किसान भाई बहनों पर इस संकट का बोझ न पड़े। साथियों, संकट के इस समय में भी भारत ने अपने तेज विकास को निरंतर जारी रखा है। प्रधानमन्त्रिणा तात्कालिकस्य केन्द्रस्य यूपीए इति संयुतेः राज्यस्य च सपादलस्य प्रशासनस्य काले नोएडा अन्ताराष्ट्रिय विमानपत्तनस्य परियोजना अग्रे न वर्धेत इत्येतदर्थम् आरोपैः आक्षिप्तम्। प्रधानमन्त्री उक्तवान् यत् भाजपा दलीय प्रशासनेन संघटितं भूत्वा इयं परियोजना तीव्रतया अग्रे वर्धिता अस्ति। एयरपोर्ट पश्चिमी उत्तर प्रदेश के किसानों, छोटे और लघु उद्योगों, यहां के नौजवानों के लिए अनेक नए अवसर लेकर आने वाला है। यहां से दुनिया के लिए विमान तो उड़ेंगे ही, साथ ही ये विकसित उत्तर प्रदेश की उड़ान का भी प्रतीक बनेगा। प्रधानमंत्री नरेंद्र मोदी मार्च मासस्य 30 दिनांके सायं 5:30 पुदुचेरी इति केन्द्रशासित प्रदेशे मेरा बूथ सबसे मजबूत संवाद कार्यक्रमे प्रतिभागितां कुर्यात्। एतस्मिन् कार्यक्रमे प्रधानमंत्री कार्यकर्तृभिः सह साक्षात् संवादं कुर्यात्, तेभ्यश्च निर्वाचनरणे विजयमन्त्रमपि दद्यात्। एतस्मात् प्राक् प्रधानमंत्री सामाजिके सञ्चारपटले एक्स इत्यत्र लिखन् पुदुचेरी इत्यत्र एनडीए संयुति प्रशासनस्य विकासकार्येषु पूर्णतः विश्वासम् अभिव्यक्तवान्। तत्र प्रधानमन्त्रिणा लिखितं यत् विगत 5 वर्षेषु द्विगुणितशक्तिमता एनडीए प्रशासनेन पुदुचेरीवासिनाम् आकाङ्क्षाः सफलतापूर्वकं पूरिताः। एतदेव कारणमस्ति यत् पुदुचेरीवासिनः एकदा पुनः एनडीए इति दलाय स्वाशिषः दातुं सन्नद्धाः सन्ति। 30 दिनांके सायं 5:30 मेरा बूथ सबसे मजबूत संवाद पुदुचेरी इत्येतस्मिन् कार्यक्रमे सम्मिलितुम् उत्सुकः अस्मि। झारखंड राज्यस्य यात्रावधौ उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः विगतदिने राज्यस्य खूंटी जनपदस्य उलिहातु ग्रामं सम्प्राप्तवान्। एषो हि ग्रामः भगवतः बिरसा मुण्डा इत्येतस्य जन्मस्थली वर्तते। अत्र उपराष्ट्रपतेः स्थानीयजनैः पारम्परिकरीत्या सह भव्यं स्वागतं विहितम्। अथ उपराष्ट्रपतये गार्ड ऑफ ऑनर इत्येतत् सम्माननं प्रदत्तम्। अत्रावसरे उपराष्ट्रपतिना साकं झारखंड राज्यस्य राज्यपालः संतोष कुमार गंगवार इत्यसौ, राज्यसभायाः उपसभापति हरिवंशः, अथ राज्य प्रशासनस्य मन्त्री डॉक्टर इरफान अंसारी इत्येषः अपि समुपस्थिताः अभवन्। एतस्मिन् अवसरे उपराष्ट्रपतिः भगवतः बिरसा मुण्डा इत्येतस्य प्रतिमायां माल्यार्पणम् अथ पूजनम् अर्चनं च कृत्वा तस्मै श्रद्धाञ्जलिं समर्पितवान्। तदनु असौ भगवतः बिरसा मुण्डा इत्येतस्य वंशजैः सममपि मेलनम् अकरोत्। रक्षामंत्री राजनाथ सिंहः पश्चिमैशिया क्षेत्रे जायमाने संघर्षे अथ घटनाक्रमाणां प्रत्युत्तरे सक्रियोपायानाम् अनुशंसार्थं संघटितस्य अनौपचारिकस्य मन्त्रिस्तरीयस्य समूहस्य उपवेशनम् अध्यक्षतां कृतवान्। नवदेहल्याः कर्तव्यभवनस्य द्वितीये खण्डे आयोजिते एतस्मिन् उपवेशने वित्तमन्त्री पदासीना श्रीमती निर्मला सीतारामन् वर्या
संसदीय कार्यमंत्री किरेन रिजिजू इत्येषः पेट्रोलियम प्राकृतिक गैस मंत्री हरदीप सिंह पुरी इत्यसौ उर्वरक मंत्री जगत प्रकाश नड्डा इत्यसौ खाद्य सार्वजनिक वितरण मंत्री प्रहलाद जोशी इत्यसौ अथ नागरिकोड्डयन मंत्री किंजरापू राम मोहन नायडू इत्यसौ च उपस्थिताः अभवन्। असम राज्ये आगामि विधानसभा निर्वाचनमालक्ष्य प्रचाराभियानं तीव्रगत्या प्रचलति। एतस्मिन् अवधौ केन्द्रीय गृहमन्त्री अमित शाहः अद्य स्वस्य असम यात्रायाः द्वितीय दिवसे 2 निर्वाचनपरे जनसभे सम्बोधयेत्। गृहमन्त्रिणः प्रथमा जनसभा तावत् सोनितपुर जनपदस्य ढेकियाजुली विधानसभा क्षेत्रे स्यात्, अतः द्वितीया च जनसभा नियता अस्ति नलबाड़ी इत्यत्र। पश्चिम एशिया क्षेत्रे प्रवर्तमानः संघर्षः तीव्रीभूतः। संयुक्त राज्य अमेरिका देशीयाः तत्र आधुनिक युद्धपोताः निर्धारितम् अभियानपरं क्षेत्रं प्राप्ताः सन्ति। तत्र च 25% सामुद्रिकसैनिकाः साक्षात् युद्धस्य सज्जतायां सन्ति। IPL 2026 इत्येतस्याः क्रिकेट् प्रतियोगितायाः आरम्भात् प्रागेव चेन्नई सुपर किंग्स दलाय महती क्षतिरभवत्। दलस्य दिग्गज क्रीडकः MS धोनिः क्षतकारणात् आदि 2 सप्ताहावधये IPL स्पर्धाभ्यः बहिः तिष्ठेत्। धोनी एतस्मिन् समये क्षतेन पीडितः पुनर्वासे अस्ति। खेलो इंडिया ट्राइबल गेम्स इत्यस्यां प्रतियोगितायां कर्णाटक दलं 15 स्वर्णपदकानि विजित्य शीर्षस्तरं भजते। ओडिशा दलं च स्वर्णपदकानि विजित्य द्वितीयस्थाने प्रवर्तते। एतद् वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।